श्रीदत्तप्रार्थना चतुष्कम् समस्तदोषशोषणम् स्वभक्तचित्ततोषणम् निजाश्रितप्रपोषणम् यतीश्वराग्र्यभूषणम् त्रयीशिरो विभूषणम् प्रदर्शितार्थदूषणम् भजे त्रिजम् गतैषणम् विभुम् विभूतिभूषणम् समस्तलोककारणम् समस्तजीवधारणम् समस्तदुष्टमारणम् कुबुद्धिशक्तिजारणम् भजद्भयाद्रिदारणम् भजत्कुकर्मवारणम् हरिम् स्वभक्ततारणम् नमामि साधुचारणम् नमाम्यहम् मुदास्पदम् निवारिताखिलापदम् समस्तदुःखतापदम् मुनीन्द्रवन्द्यते पदम् यदञ्चितान्तरामदम् विहाय नित्यसम्मदम् प्रयान्ति नैव तेभिदम् मुहुर्भजन्ति चाविदम् प्रसीद सर्वचेतने प्रसीद बुद्धिचेतने स्वभक्तहृन्निकेतने सदान्तदुःखशासने त्वमेव मे प्रसूर्मता त्वमेव मे प्रभो पिता त्वमेव मे किलेहितार्थदोऽखिलाकतोविता इति श्रीमद्वासुदेवानन्द सरस्वती विरचितम् श्रीदत्तात्रेय प्रार्थना चतुष्कम् सम्पूर्णम्। दत्तात्रेय अष्टोत्तरशतनामावळि स्तोत्रम्। ओङ्कारतत्त्वरूपाय दिव्यज्ञात्मने नमः। नमोऽतीतमहाधाम्य ऐन्द्रद्याओजसे नमः। नष्टमत्सरगम्याय अगम्याचारात्मवर्त्मने मोचितामेद्यकृतये क्रीम्लीयश्वाणितश्रिये मोहादिविभ्रमान्ताय बहुकायधराय च भक्तदुर्वैभवच्छेत्रे क्लीम्बीरवरजापिने भवहेतुविनाशाय राजच्छोराधराय च गतिप्रकम्पिताण्डाय चारुण्याय तवाहवे गतगर्वप्रियायास्तु यमालियतचेतसे वशिता जातवश्याय मुण्डिने अनसूयवे मदद्वरेण्यवाग्जाल विस्पष्टविविधात्मने तपोधनप्रसन्नाय ईडावतिस्तुतकीर्तये तेजोमण्यन्तरङ्गाय अध्वरसद्मविहापिने आन्तरस्थानसंस्थाय ऐश्वर्यसौतगीतये वातादिभययुग्भाव हेतवे हेतुहेतवे जगदात्मात्मभूताय विद्विषट्षड्घातिने सुरवर्गोद्धृते भूत्या असुरावासमेलिने नेत्रे च नयनाग्ने चेतनाय महात्मने देवाधिदेवदेवाय वसुधासुरपालिने याजिनामग्रगण्याय ब्राह्मीयजपतुष्टये वासनावनदावाय धूलियुद्धेहमालिने यतिसन्न्यासिगतये दत्तात्रेयेति संविदे यजनास्य भुजेयाय तारकावासगामिने महाजवास्पृग्रूपाय आताकाराय विरूपिणे नराय विप्रदीपाय यशस्वि यशसे नमः हारिणे
प्रोज्वलाङ्गाय अत्रे तनूजाय शम्भवे मोचितामरसङ्घाय धीमताम् धीकराय च बलिष्ठविप्रलभ्याय यागहोमप्रियाय च भजन्महिमविख्यात्रे अमराय महिमच्छिदे लाभाय मुण्डिपूज्याय यमिने हेममालिने गतोपादिव्यादये च हिरण्याहितकान्तये यतीन्द्रचर्याम् ददते नरभावौषधाय च वरिष्ठयोगिपूज्याय तन्तुसङ्गन्वते नमः स्वात्मगाथासु तीर्थाय सुश्रिये षट्कराय च तेजोमयोत्तमाङ्गाय नोदनानोद्यकर्मणे आन्याप्तिमृतिविज्ञात्र ओङ्कारितस्वर्तये ऋक्षृङ्गणस्येतकृते दर्शनाविषयात्मने राङ्कवाततवस्त्राय नरतत्त्वप्रकाशिने द्राविडप्रणदाधाय आप्तस्वजिष्णुस्वराशये राजत्र्यास्यैकरूपाय मस्ताय वसुबन्धवे यतये चोदनातीत प्रचारप्रभवे नमः मानरोषविहीनाय शिष्यसंसिद्धिकारिणे गन्त्रे पादविहीनाय चोदनाचोदितात्मने यमीयसे नर्कदुःख वारिणे खण्डितात्मने ह्रीं बीजाय अर्जुनेष्टाय दर्शनादर्शितात्मने नतिसन्तुष्टचित्ताय यतये ब्रह्मचारिणे इत्येष सत्स्तवो वृत्तो अयार्कम् देयात् प्रजापिने मस्करीशो मनुस्यूतः परब्रह्मपदप्रदः इति अनेकमन्त्रगर्भितम् श्रीदत्तात्रेय अष्टोत्तरशतनामावलिस्तोत्रम् सम्पूर्णम्। श्रीदत्तात्रेयवज्रकवचम्। श्रीदत्तात्रेयाय नमः। ऋषयपूचुः कथम् सङ्कल्पसिद्धिः स्यात् वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणाम् साधनम् किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रम् सङ्कल्पसाधनम् सकृद्वुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितम् दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम् रत्नसिंहासनासीनम् प्रसन्नम् परमेश्वरम् मन्दस्मितमुखाम्भोजम् शङ्करम् प्राह पार्वती। श्रीदेव्युवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशः तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै। इदानीम् द्रष्टुमिच्छामि विशेषेण महीतलम् इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीम् प्रत्यभाषत। मयेदानीम् त्वया सार्धम् वृषमारुह्य गम्यते इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलम् द्रष्टुम् गौर्या चित्राणि दर्शयन् क्वचिद्विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तम् बिल्लम् परशुधारिणम् वर्ध्यमानम् महाव्याघ्रम् नखदंश्राभिरावृतम्
अतीव चित्रचारित्र्यम् वज्रकायसमायुतम् अप्रयत्नमनायासम् अखिन्नम् सुखमास्तितम् पलायन्तम् मृगम् पश्चात् व्याघ्रो भीत्या पलायितः एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम् श्रीपार्वत्युवाच किमाश्चर्यम् अग्रे शम्भो निरीक्ष्यताम् इत्युक्तः स ततः शम्भुः दृष्ट्वा प्राह पुराणवित् श्रीशङ्कर उवाच गौरिवक्ष्यामि ते चित्रम् अवाङ्मानसगोचरम् अदृष्टपूर्वमस्माभिः नास्ति किञ्चिन्न कुत्रचित् मया सम्यक् समासेन वक्ष्यते शृणु पार्वती अयम् दूरश्रवा नाम बिल्लः परमधार्मिकः समित्कुशप्रसूनानि कन्दमूलफलादिकम् प्रत्यहम् विपिनम् गत्वा समादाय प्रयासतः प्रिये पूर्वम् मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दयाम् कुर्वते सर्वमौनिनः दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदस्मरत्सिद्धम् दत्तात्रेयम् दिगम्बरम् दत्तात्रेयस्मृगामि चेतिहासम् परीक्षितम् तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयसमुत्थितः तम् दृष्ट्वाश्चर्यतोषाभ्याम् दलादनमहामुनिः सम्पूज्याग्रे निषीदन्तम् दत्तात्रेयमुवाच तम् मयोपभूतः सम्प्राप्तो दत्तात्रेयमहामुने स्मर्तृगामी त्वमित्येतत् किम् वदन्ती परीक्षितुम् मयाद्य संस्मृतोऽसि त्वम् अपराधम् क्षमस्व मे दत्तात्रेयो मुनिम् प्राह मम प्रकृतिरीदृशी अभक्त्या वा सुभक्त्या वा यस्मरेन्मामनन्यधीः तदानीम् तमुपागत्य ददामि तदभीप्सितम् दत्तात्रेयो मुनिम् प्राह दलादनमुनीश्वरम् यदिष्टम् तद्वृणीष्व त्वम् यत्प्राप्तोऽहम् त्वया स्मृतः दत्तात्रेयम् मुनिः प्राह मया किमपि नोच्यते त्वच्चित्ते यत्स्थितम् तन्मे प्रयच्छ मुनिपुङ्गव श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचम् गृहाणीत्यवदन्मुनिम् तथेत्यङ्गीकृतवते दलादमुनये मुनिः स्ववज्रकवचम् प्राह ऋषिश्चन्दः पुरःसरम् न्यासम् ध्यानम् फलम् तत्र प्रयोजनमशेषतः अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप्छन्दः श्रीदत्तात्रेयो देवता द्राम् बीजम् आम् शक्तिः क्रौम् कीलकम् ओमात्मने नमः ॐ ह्रीम् मनसे नमः ॐ आम् ह्रीम् श्रीम् सौः ॐ क्लाम् क्लीम् क्लूम् क्लैम् क्लौम् क्लः श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ द्राम् अङ्गुष्टाभ्याम् नमः ॐ द्रीम् तर्जनीभ्याम् नमः ॐ द्रूम् मध्यमाभ्याम् नमः ॐ द्रैम् अनामिकाभ्याम् नमः ॐ द्रौम् कनिष्ठिकाभ्याम् नमः ॐ द्रः करतलकरपृष्ठाभ्याम् नमः एवम् हृदयानिन्यासः ॐ भूर्भुवस्वरोम् इति दिग्बन्धः जगदङ्कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्र चन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्तिमुक्तिप्रदायकः वाराणसीपुरस्नायी ओढापुरजपादरः माहुलीपुरभिक्षाशी सह्यशायी दिगम्बरः इन्द्रनीलसमाकारः चन्द्रकान्तिसमद्युतिः वैडूर्यसदृशस्फूर्तिः चलत्किञ्चिज्जटाधरः स्निग्धदावल्ययुक्ताक्षो अत्यन्तनीलकनीनिकः भ्रूवक्षश्मश्रुनीलाङ्कः शशाङ्कसदृशाननः
हासनिर्जितनीहारः कण्ठनिर्जितकम्बुकः मांसलांसो दीर्घबाहुः पाणिनिर्जितपल्लवः विशालपीनवक्षश्च ताम्रपाणिर्दलोदरः पृथुलः श्रोणिललितो विशालजगनस्थलः रम्भास्तम्भोपमानोरुः जानुपूर्वैकजङ्घकः गूढगुल्पः कूर्मपृष्ठो रसत्पादोपरिस्थलः रक्तारविन्दसदृश रमणीयपदाधरः चर्माम्बरधरो योगी स्मर्तृगामी क्षणे क्षणे ज्ञानोपदेशनिरतो विपद्हरणदीक्षितः सिद्धासनसमासीन रुचिकायोहसन्मुखः वामहस्तेन वरदो दक्षिणेनाभयङ्करः बालोन्मत्तपिशाचीभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगः सर्वकामदः भस्मोद्धूलितसर्वाङ्गो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन्मुक्तो न संशयः एवम् ध्यात्वा अनन्यचित्तो मद्वज्रकवचम् पठेत् मामेव पश्यन् सर्वत्र समया सह सञ्चरेत् दिगम्बरम् भस्मसुगन्धलेपनम् चक्रम् त्रिशूलम् डमरुम् गदायुधम् पद्मासनम् योगिमुनीन्द्रवन्दितम् दत्तेति नाम स्मरणेन नित्यम् ॐ दत्तात्रेय शिरः पातु सहस्राब्जेषु संस्थितः बालम् पात्वानसूयेयः चन्द्रमण्डलमध्यगः कूर्चम् मनोमयः पातु हंसम् द्विदलपद्मभूः ज्योतिरूपोक्षिणी पातु पातु शब्दात्मकश्रुति नासिकाम् पातु गन्धात्मा मुखम् पातु रसात्मकः जिह्वाम् वेदात्मकः पातु दन्तोष्टौ पातु धार्मिकः कपोलावत्रिभूः पातु पात्वशेषम् ममात्मवित् स्वरात्मा षोडशाराज्य स्थितः स्वात्मावताद्गलम् स्कन्दौ चन्द्रानुजः पातु भुजौ पातु कृतादिभूः जतृणी शत्रुजित् पातु पातु वक्षस्थलम् हरिः कादिताम् तद्वादशार पद्मको मरुदात्मकः योगीश्वरेश्वरः पातु हृदयम् हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितस्मृतः हठयोगादियोगज्ञः कुक्षी पातु कृपानिधिः डकारादिफकारान्त दशारसरसीरुहे नाभिस्थले वर्तमानो नाभिम् वन्यात्मकोऽवतु वह्नितत्त्वमयो योगी रक्षतान् मणिपूरकम् कटिम् कटिस्थब्रह्माण्ड वासुदेवात्मकोऽवतु वकारादिलकारान्त षट्पत्राम्बुजबोधकः जलतत्त्वमयो योगी स्वाधिष्ठानम् ममावतु सिद्धासनसमासीन ऊरु सिद्धेश्वरोऽवतु वादिसान्तचतुष्पत्र सरोरुहनिबोधकः मूलाधारम् महीरूपो रक्षताद्वीर्यनिग्रही पृष्ठम् च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्गे पात्वधूतेन्द्रः पात्वन्वीतीर्थपावनः सर्वाङ्गम् पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रक्तम् भक्तिप्रियोऽवतु मांसम् मांसकरः पातु मज्जाम् मज्जात्मकोऽवतु अस्थीनि स्थिरधीः पायात् मेधान् वेदाः प्रपालयेत् शुक्रम् सुखकरः पातु चित्तम् पातु दृढाकृतिः मनोबुद्धिमहङ्कारम् ऋषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः बन्धून् बन्धूत्तमः पायात् शत्रुभ्यः पातु शत्रुजित् गृहारामधनक्षेत्र पुत्रादीन् शङ्करोऽवतु भार्याम् प्रकृतिवित् पातु पश्वादीन् पातु शार्ङ्गभृत् प्राणान् पातु प्रधानज्ञो भक्ष्यादीन् पातु भास्करः सुखम् चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिम् भूतेश्वरो मम प्राच्याम् विषहरः पातु पात्वाग्नेयाम् मखात्मकः याम् याम् धर्मात्मकः पातु
नैऋत्याम् सर्ववैरिहृत् वराहः पातु वारुण्याम् वायव्याम् प्राणदोऽवतु कौबेर्याम् धनदः पातु पात्वैशान्याम् महागुरुः ऊर्ध्वम् पातु महासिद्धः पात्वदस्ताज्जटाधरः रक्षाहीनम् तु यत्स्थानम् रक्षत्वादिमुनीश्वरः मालामन्त्रजपः हृदयादिन्यासः एतन्मे वज्रकवचम् यः पठेत् शृणुयादपि वज्रकायश्चिरञ्जीवी दत्तात्रेयोऽहमब्रुवम् त्यागी भोगी महायोगी सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोऽद्य वर्तते इत्युक्त्वान्तर्ददे योगी दत्तात्रेयो दिगम्बरः दलादनोऽपि यतज्जप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवा नाम तदानीम् श्रुतवानिदम् सकृच्छवनमात्रेण वज्राङ्गो भवदप्यसौ इत्येतद्वज्रकवचम् दत्तात्रेयस्य योगिनः श्रुत्वा शेषम् शम्भुमुखात् पुनरप्याह पार्वती पार्वत्युवाच एतत्कवचमाहात्म्यम् वद विस्तरतो मम पुत्रकेन कदा जाप्यम् किम् यज्जाप्यम् कथम् उवाच शम्भुस्तत्सर्वम् पार्वत्या विनयोदितम् श्रीशिव उवाच शृणु पार्वति वक्ष्यामि समाहितमनाविलम् धर्मार्थकाममोक्षाणाम् इदमेव परायणम् अस्त्यश्वरथपादादि सर्वैश्वर्यप्रदायकम् पुत्रमित्रकलत्रादि सर्वसन्तोषसाधनम् वेदशास्त्रादिविद्यानाम् निधानम् परमम् हितत् सङ्गीतशास्त्रसाहित्य सत्कवित्वविधायकम् बुद्धिविद्या स्मृतिप्रज्ञा मतिप्रौढिप्रदायकम् सर्वसन्तोषकरणम् सर्वदुःखनिवारणम् शत्रुसंहारकम् शीघ्रम् यशकीर्तिविवर्धनम् अष्टसङ्ख्या महारोगाः सन्निपातास्त्रयोदश षण्णवत्यक्षिरोगाश्च विंशतिर्मेहरोगकाः अष्टादश तु कुष्ठानि गुल्मान्यष्टविधान्यपि अशीतिर्वातरोगाश्च चत्वारिंशत्तु पैथिकाः विंशतिश्लेष्मरोगाश्च क्षयचातुर्थिकादयः मन्त्रयन्त्रकुयोगाद्याः कल्पतन्त्रादिनिर्मिताः ब्रह्मराक्षसवेताल कूष्माण्डादिग्रहोद्भवाः सङ्ग्रजादेशकालास्थाः तापत्रयसमुत्थिताः नवग्रहसमुद्भूता महापातकसम्भवाः सर्वे रोगाः प्रणश्यन्ति सहस्रावर्तनाध्रुवम् अयुतावृत्तिमात्रेण वन्द्या पुत्रवती भवेत् अयुतद्वितया वृत्त्या हि अपमृत्युजयो भवेत् अयुतत्रितयाच्चैव खेचरत्वम् प्रजायते सहस्रादयुतादर्वाक् सर्वकार्याणि साधयेत् रक्षावृत्त्या कार्यसिद्धिः भवत्येव न संशयः विषवृक्षस्य मूलेषु तिष्ठन् वै दक्षिणामुखः कुरुते मासमात्रेण वैरिणम् विकलेन्द्रियम् औदुम्बरतरोर्मूले वृद्धिकामेन जाप्यते श्रीवृक्षमूले श्रीकामी इन्द्रिणी शान्तिकर्मणि ओजस्कामोऽश्वत्थमूले श्रीकामैः सहकारके ज्ञानार्थी तुलसीमूले गर्भगेः सुतार्थिभिः धनार्थिभिस्तु सुक्षेत्रे पशुकामैस्तु गोष्ठके देवालये सर्वकामैः तत्काले सर्वदर्शितम् नाभिमात्रजले स्थित्वा भानुमालोक्य यो जपेत् युद्धे वा शास्त्रवादे वा सहस्रेण जयो भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रौ कवचम् पठेत् ज्वरापस्मारकुष्ठादि तापज्वरनिवारणम् यत्र यस्या स्थिरम् यद्यत् प्रसन्नम् तन्निवर्तते तेन तत्र हि जप्तव्यम् ततः सिद्धिर्भवेद्ध्रुवम् इत्युक्तवान् शिवो गौर्यै रहस्यम् परमम् शुभम् यः पठेद्वज्रकवचम् दत्तात्रेयसमो भवेत् एवम् शिवेन कथितम् किमवत्सुतायै प्रोक्तम् दलादमुनये अत्रिसुतेन पूर्वम् यः कोऽपि वज्रकवचम् पठतीह लोके
दत्तोपमश्चरति योगिवरश्चिरायुः इति श्रीरुद्रयामले हिमवत्खण्डे मन्त्रशास्त्रे उमामहेश्वरसंवादे श्रीदत्तात्रेयवज्रकवचस्तोत्रम् सम्पूर्णम्। श्रीदत्तात्रेयस्तोत्रम्। जटाधरम् पाण्डुरङ्गम् शूलहस्तम् कृपानिधिम् सर्वरोगहरम् देवम् दत्तात्रेयमहम् भजे। अस्य श्रीदत्तात्रेयस्तोत्रमहामन्त्रस्य भगवान् नारद ऋषिः अनुष्टुप्छन्दः श्रीदत्त परमात्मा देवता श्रीदत्तप्रीत्यर्थे जपे विनियोगः जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तु ते। जराजन्मविनाशाय देहशुद्धिकराय च दिगम्बरदयामूर्ते दत्तात्रेय नमोऽस्तु ते। कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोऽस्तु ते। ह्रस्वदीर्घकृशस्थूल नामगोत्रविवर्जित पञ्चभूतैकदीप्ताय दत्तात्रेय नमोऽस्तु ते। यज्ञभोक्त्रे च यज्ञाय यज्ञरूपधराय च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते। आदौ ब्रह्मा मध्ये विष्णुः अन्ते देवः सदाशिवः मूर्तित्रयस्वरूपाय दत्तात्रेय नमोऽस्तु ते। भोगालयाय भोगाय योगयोग्याय धारिणे जितेन्द्रियजितज्ञाय दत्तात्रेय नमोऽस्तु ते। दिगम्बराय दिव्याय दिव्यरूपधराय च सदोदितपरब्रह्म दत्तात्रेय नमोऽस्तु ते। जम्बुद्वीपे महाक्षेत्रे मातापुरनिवासिने जयमानसताम् देव दत्तात्रेय नमोऽस्तु ते। भिक्षाटनम् गृहे ग्रामे पात्रम् हेममयम् करे नानास्वादमयी भिक्षा दत्तात्रेय नमोऽस्तु ते। ब्रह्मज्ञानमयी मुद्रा वस्त्रे चाकाशभूतले प्रज्ञानजनबोधाय दत्तात्रेय नमोऽस्तु ते। अवधूत सदानन्द परब्रह्मस्वरूपिणे विदेहदेहरूपाय दत्तात्रेय नमोऽस्तु ते। सत्यरूप सदाचार सत्यधर्मपरायण सत्याश्रयपरोक्षाय दत्तात्रेय नमोऽस्तु ते। शूलहस्तगदापाणे वनमालासुकन्धर यज्ञसूत्रधर ब्रह्मन् दत्तात्रेय नमोऽस्तु ते। क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरस्तोत्र दत्तात्रेय नमोऽस्तु ते। दत्तविद्याढ्यलक्ष्मीश दत्तस्वात्मस्वरूपिणे गुणनिर्गुणरूपाय दत्तात्रेय नमोऽस्तु ते। शत्रुनाशकरम् स्तोत्रम् ज्ञानविज्ञानदायकम् सर्वपापम् शमम् याति दत्तात्रेय नमोऽस्तु ते। इदम् स्तोत्रम् महद्दिव्यम् दत्तप्रत्यक्षकारकम्
दत्तात्रेयप्रसादाच्च नारदेन प्रकीर्तितम् इति श्रीनारदपुराणे नारदविरचितम् दत्तात्रेयस्तोत्रम्।